त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नो तिभिः सीदसादनम्। ॐ श्रीमहागणाधिपतये नमः। ॐ श्रीसरस्वत्यै नमः। ॐ श्रीवेदपुरुषाय नमः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं बिन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीरमा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामाद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे अस्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तु माया तरायाश्च बाह्या अलक्ष्मीः उपैतुमां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्त्यमृद्ध्यं ददातु मे क्षुक्तिपाशामलाञ्ज्येष्ठामलक्ष्मि नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वा निर्नुद मे गृहात् गन्धद्वारां धुरादर्शां नित्यपुष्टा करीषिणीम् ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियम् श्रीर्मे भजत अलक्ष्मीर्मे नश्यत मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनागुं रूपमन्नस्य मयि श्रयताय यजः कर्दमेन प्रजा भूता मयि सम्भव कर्दमान् श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चक्लीतव समे गृहे निच देवीन्मातरं श्रियं वासय मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रायकरिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावोदा स्योश्वान विन्देयं पुरुषानहम् महादेव्यै च विद्महे विष्णुपत्न्ये च धीमहि तन्नो लक्ष्मीः प्रचोदयात्।